अथ चतुस्सप्तमितमस्तर्गः तां तथा गर्हयित्वा तु मातरं भरतस्तथा ऋषेण महताविष्टक् पुनरेवाब्रवीद्वचः राज्याद्भ्रंसस्त्व कैकेयी नृशंसे दुष्टचारिणी परित्यक्ता च धर्मेण मा भृतं रुदति भवा किं नु ते दूषयद्राजा रामो वा भृशधार्मिकः ययोर्मृत्युर्विवासश्च त्वत्कृते तुल्यमागतौ भ्रूणहत्यामसि प्राप्ता कुलस्यास्य विनाशनात् कैकेयी नरकं गच्छ मा च भर्तृसलोकतां यत्त्वया हि दृशं पापं कृतं घोरेण कर्मणा सर्वलोकप्रियं हित्वा मामाप्यापादितं भयं त्वत्कृते मे पिता वृत्तो रामश्चारण्यमाश्रितः अयसो जीवलोके च त्वयाहं प्रतिपादितः मातृरूपे ममामित्रे नृशंसे राज्यकामुके नतीहमविभाष्योऽस्मि दुर्वृत्ते पतिघातिनी कौसल्या च सुमित्रा च याश्चार्या मम मातरः दुःखेन महताविष्टास्त्वां प्राप्य कुलदूषणम् न त्वमव स्वपतेः कन्या धर्मराजस्य धीमतः राक्षसी तत्र जातासि कुलप्रध्वंसिनी पितुः यत्त्वया धार्मिको रामो नित्यं नित्सत्यपरायणः वनं प्रस्थापितो दुःखात् पिता च त्रिदिवं गतः यत्प्रधात्नासि तत्पापं मयि पित्रा विना कृते भ्रातृभ्यां च परित्यक्ते सर्वलोकस्य चाप्रिये कौसल्यां धर्मसंयुक्तां वियुक्तां पापनिश्चये कृत्वा कं प्राप्स्यसि त्वद्यलोकं निरयगामिनी किं नावबुध्यसे क्रूरे नियतं बन्धुसंश्रयं ज्येष्ठं पितृसमं रामं कौसल्यायात्मसंभवम् अङ्गप्रत्यङ्गज पुत्रो हृदयाश्चापि जायते तस्मात् प्रियतमो मातु प्रिया एव तु बान्धवाः अन्यदा किल धर्मज्ञा सुरभिक्सुरसम्मता वहामानौ ददर्शोर्व्यां पुत्रौ विगतचेतसौ तावत्तदिवसं श्रान्तौ दृष्ट्वा पुत्रौ महीतले रुरोदपुत्रशोकेन बाष्पपर्याकुले क्षणा अधस्ताद्व्रजस्तस्याः सुरराज्ञो महात्मनः बिन्दभक्पतिता गात्रे सूक्ष्माः सुरभिगन्धिनः इन्द्रोऽप्यसृशिनापातं तं स्वगात्रे पुण्यगन्धिनं सुरभिं मन्यते दृष्ट्वा भूयसीं तां सुरेश्वरः निरीक्षमाणस्य क्रस्तां ददर्श सुरभिं स्थिताम् आकाशे विष्टितां दीनां रुदतीं पृशदुःखितां तां दृष्ट्वा शोकसन्तप्तां वज्रपाणिर्यशस्विनीं इन्द्रः प्राञ्जलिरुद्विग्नः सुरराजो ब्रवीद्वचः भयं कश्चिन्न चास्मासु कुतश्चित् विद्यते महतु कुतो निमित्तः शोकस्ते ब्रूहि सर्वहितैषिणी एवमुक्ता तु सुरभिः सुरराजेन धीमता प्रत्युवाच ततो धीरा वाक्यं वाक्यविशारदं शान्तं पापं नव कश्चित् कुतश्चिदमराधिपम् अहं मग्नौ तु शोचामि स्वपुत्रौ विषमे स्थितौ एतौ दृष्ट्वा कृशौ दीना सूर्यरश्मिप्रतापितौ आर्यमानौ बवीवर्धौ कर्षकेण सुराधिपा मम कायात् प्रसूतौ हि दुःखितौ भारपीडितौ यौ दृष्ट्वा परितप्येहं नास्ति पुत्रसमक्प्रियः यस्याः पुत्रसहस्रैस्तु कृष्णं व्याप्तमिदं जगतु तां दृष्ट्वा रुदतीं शक्रो न स्तुतान् मन्यते परम्।
ಸದಾ ಪ್ರತಿಮವೃತ್ತಾಯ ಲೋಕಧಾರಣ ಕಾಮ್ಯಯ ಶ್ರೀಮತ್ಯ ಗುಣನಿತ್ಯಾಯ ಸ್ವಭಾವ ಪರಿಚೇಷ್ಟಯ ಯಸ್ಯಾಹ ಪುತ್ರ ಸಹಸ್ರಾಣಿ ಸಾಪಿ ಸೋಚತಿ ಕಾಮಧುಕು ಕಿಂ ಪುನರ್ಯಾ ವಿನಾ ರಾಮಂ ಕೌಸಲ್ಯ ವರ್ತಯಿಷ್ಯತಿ ಏಕ ಪುತ್ರ ಚ ಸಾಧ್ವೀ ಚ ವಿಭಸ್ಸೇಯಂ ತ್ವಯಾ ಕೃತಾ ತಸ್ಮಾತ್ ತ್ವಂ ಸತತಂ ದುಃಖಂ ಪ್ರೀತ್ಯ ಚೇಹ ಚ ಲಕ್ಷ್ಯಸಿ ಅಹಂ ಖ್ಯಾಪಚಿತಂ ಭ್ರಾತುಃ ಪಿತುಶ್ಚ ಸಕಲಾಮಿ ಮಾಂ ವರ್ಧನಂ ಯಶಸಶ್ಚಾಪಿ ಕರಿಷ್ಯಾಮಿ ನ ಸಂಶಯಃ ಆನಾಯಯಿತ್ವಾ ತನಯಂ ಕೌಸಲ್ಯಾಯ ಮಹಾಬಲಂ ಸ್ವಯಮೇವ ಪ್ರವೀಕ್ಷ್ಯಾಮಿ ವನಂ ಮುನಿ ನಿಷೇವಿತಂ ನ ಹ್ಯಹಂ ಪಾಪ ಸಂಕಲ್ಪಿ ಪಾಪಿ ಪಾಪಂ ತ್ವಯಾ ಕೃತಂ ಸಕ್ತೋ ಧಾರಯಿತುಂ ಪೌರೈರಸ್ರುಕಂಠೈರ್ ನಿರೀಕ್ಷತಃ ಸಾತ್ವಮಗ್ನಿಂ ಪ್ರವಿಶ ವಾ ಸ್ವಯಂ ವಾ ದಂಡಕಾಸ್ಕಾನ್ವಿಷ ರಜ್ಜುಂ ಬಧಾನ ವಾ ಕಂಠೀ ನಹಿತೀತ್ಯತ್ಪರಾಯಣಂ ಅಹಮಪ್ಯವನಿಂ ಪ್ರಾಪ್ತಿ ರಾಮೇ ಸತ್ಯ ಪರಾಕ್ರಮೇ ಕೃತಕೃತ್ಯೋ ಭವಿಷ್ಯಾಮಿ ವಿಪ್ರವಾಸಿತ ಕಲ್ಮಷಃ ಇತಿ ನಾಗೈವಾರಣ್ಯೇ ತೋಮರಾಂಕುಶ ಸಂಶೋಧಿತಃ ಪಪಾತ ಭುವಿ ಸಂಕ್ರುದ್ಧೋ ನಿಸ್ವಸನ್ನಿವ ಪನ್ನಗಃ ಸಂರಕ್ತ ನೇತ್ರಕ್ಸಿಥಿಲಾಂಬರಸ್ತಥಾ ವಿತೂತ ಸರ್ವಾಭರಣಃ ಪರಂ ತಪಃ ಬಭೂವ ಭೂಮೌ ಪತಿತೋ ನೃಪಾತ್ಮಜಃ ಸಜೀಪತಿ ಕೇತುರಿವೋತ್ಸವ ಕ್ಷಯೇ ಇತ್ಯಾರ್ಷೇ ಶ್ರೀಮದ್ ರಾಮಾಯಣೇ ಆದಿಕಾವ್ಯೇ ಅಯೋಧ್ಯಾಕಾಂಡೇ ಚತುಸ್ಸಪ್ತತಿತಮಃ ಸರ್ಗಃ